ॐ श्रीगुरुभ्यो नमः हरिः ॐ रात्रिव्यक्षदायति पुरुत्रादेव्या अक्षभिः विश्वा अधिश्रियो अधृतम् उर्वप्रा अमत्या निवृतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुससारमस्कृतो ससं देव्या आयति अपेदुवासते तमाः सा नो अद्यस्या वयन्नितेयामन्नमिक्ष्मै वृक्षेण वसतिं वया निग्रामासो अभिक्षत निपद्मन्तो निपक्षिणा निःसेनासश्चिदर्थिना यावया वृक्षा मृगीयमयस्ते नमो ओर्ये अदा नः सुतरा भव उपमापेऽपि सत्तमकृष्ट्यं व्यक्तमस्थितम् उशरुणे वयातय उपते वा इवाकरं वृणिष्य दुहि तद्दिव रात्रिस्तो मन्यजिज्ञुषे हरिः ॐ।